मेरे चैनल पर आप सभी का फिर से स्वागत है। आज बुधवार है। बुधवार को हम गणेश भगवान की पूजा अर्चना करते हैं। प्रिय भक्तों, यदि आप आर्थिक तंगी से परेशान हैं और आपके कारोबार में बढ़ोतरी नहीं हो रही, आपके व्यापार में घाटे पे घाटा होता जा रहा है, तो आपको बुधवार के दिन भगवान गणेश के इस दिव्य मंत्र का जाप करना है। आप देखेंगे कि आपकी आर्थिक तंगी संबंधी सभी समस्याएं खत्म हो जाएगी, व्यापार में बढ़ोतरी होगी, कारोबार अच्छा चलेगा, आपके ऊपर अपार धन की वर्षा होगी। तो चलिए जानते हैं भगवान गणेश का वो दिव्य मंत्र। उससे पहले यदि आपने मेरी इस वीडियो को लाइक नहीं किया तो लाइक कर दे और चैनल पर नए हैं तो चैनल को जल्दी से जल्दी सब्सक्राइब कर दें। प्रिय भक्तों, भगवान गणेश का ये दिव्य मंत्र पूरे सच्चे मन से सुने, वह 108 बार सुने, तभी आपको इसका लाभ मिलेगा, अन्यथा नहीं। मंत्र त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे। बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपायः नित्याय सत्याय च नित्यबुद्धि नित्यं निरीहाय नमोऽस्तु नित्यम्।